सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। चैतन्यदेवः सुप्रसिद्धः साधुश्रेष्ठः। सः नवद्वीपे निवासं करोति स्म। चैतन्यदेवस्य बहवः भक्ताः आसन्। तेषु अन्यतमः श्रीवासपण्डितः। कदाचित् श्रीवासपण्डितः स्वस्य गृहे चैतन्यदेवस्य सङ्कीर्तनसभाम् आयोजितवान् आसीत्। बहवः भक्ताः तत्र सम्मिलिताः आसन्। रात्रौ सङ्कीर्तनसभा प्राचलत्। चैतन्यदेवः भक्तानां द्वारा अपि नृत्यकीर्तनादिकं कारितवान्। सर्वे अत्यन्तं भक्त्या तत्र भागं वहन्तः आसन्। तन्मध्ये अकस्मात् श्रीवासस्य पुत्रः सहसा मृतः अभवत्। श्रीवासस्य पत्नी शोकाकुला सती उच्चैः क्रन्दितुम् आरब्धवती। अन्याः सर्वाः महिलाः अपि क्रन्दितुम् आरब्धवत्यः। श्रीवासस्य विशालस्य गृहस्य अन्तः कस्मिंश्चित् प्रकोष्ठे एतत् प्रवृत्तम्। तदा चैतन्यदेवादयः तु बहिः सभागृहे आसन् इत्यतः ते केऽपि एतां वार्तां न ज्ञातवन्तः। मध्ये गृहाभ्यन्तरं प्रविष्टः श्रीवासपण्डितः स्वपुत्रं मृतं दृष्टवान्। सोऽपि नितरां दुःखितः जातः। तदापि सः सर्वाः सान्त्वमुक्तवान्। कयापि रोदनं न कर्तव्यं, यतः चैतन्यदेवः साक्षात् ईश्वरः। स अधुना मृत्युकीर्तनसुतारसम् आस्वादयन् अस्ति। रोदनध्वनिना तस्य विघ्नः भवति। अतः कापि न रोदतु। भगवतः सेवासुखादानमेव जीवानां परमं कर्तव्यमिति। एवं ताः सर्वाः समादाय श्रीवासस्य बहिः सभागृहम् आगतवान्। कीर्तने मग्नः अभवत् सः। परन्तु अत्रन्तरे चैतन्यदेवः उक्तवान्, अद्य कथं मया कीर्तने आनन्दः न अनुभूयते। नूतनमेव श्रीवासस्य गृहे किमपि अशुभकरं घटितं स्यात् इति। तत् श्रुत्वा सर्वे भक्ताः चैतन्यदेवमेव विस्मयेन दृष्टवन्तः। कश्चन अन्तः गत्वा विचार्य आगत्य उक्तवान्, श्रीवासस्य पुत्रः मृतः अस्ति इति। चैतन्यदेवः उक्तवान्, कथम् अधुनापि सः मां न सूचितवान् इति। भक्ताः वदत्, भवतः नृत्यसुख विघ्नः भवेत् इति कृत्वा तेन एवं कृतम् इति। चैतन्यदेवः सर्वैः भक्तैः सह अन्तः गतवान्। तत्र श्रीवासस्य पुत्रस्य मृतशरीरं दृष्टम्। चैतन्यदेवः तत् उद्दिश्य उक्तवान्, भोः वत्स, कथं पितरं परित्यज्य गच्छति भवान् इति। अहो आश्चर्यम्। तदा सः मृतः बालः प्राणान् प्राप्य उक्तवान्, प्रभो, सर्वं भवतः विधानं। कर्मफलवशात् जीवाः जायन्ति प्रियन्ति च। मम कर्मफलं समाप्तम्, अतः एष मम गमनकालः। एवमुक्त्वा सः बालः पुनः मृतः अभवत्। चैतन्यदेवः तदा श्रीवासमुक्तवान्, भवान् पुत्रशोकं परित्यज्य मम सेवासुखमेव श्रेष्ठं मतवान्। चिन्तां मां करोतु। अहम् इतः परं भवतः पुत्ररूपेण स्थास्यामि इति। अनन्तरं सः तदा स्थितवान् अपि।